ओम मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र परिभाषाप्रकरणे वयं भवामः। अस्य परिभाषाप्रकरणस्य अस्माकं चतुर्थः पाठः गतपाठः प्रवृत्तः। तस्मिन् पाठे अस्माभिः आद्यन्तौ टकितौ इति सूत्रस्थः विचारः सूक्ष्मतया कृतः। तत्र आद्यन्तौ टकितौ इति द्वयोः पदयोः आद्यन्तौ इत्यस्य पदस्य तत्र द्वन्द्वसमासाय पूर्वपक्षम् उपस्थाप्य काचित् आपत्तिः प्रकटिता। मिलितानाम् एकत्र अन्वयः भवति, तत्र इतरेतरयोगस्य लक्षणम् उच्यते। परन्तु अत्र तु आदेः अन्वयः तिति, अन्तस्य च अन्वयः किति इति कृत्वा द्वन्द्वसमासाय काचित् आपत्तिः प्रकट्यते। अतः परन्तु युक्त्या तत्र समासः साध्यते। नाम तत्र प्रथमतः समुदायरूपेण परस्परं युगलयोः अन्वयबोधमादाय द्वन्द्वप्रवृत्तिः भवति इति। तदनन्तरं यथासङ्ख्यसूत्रपर्यालोचनया अथवा यथासङ्ख्यसूत्रस्य उपस्थित्या तत्र आदेः टिति अन्वयः स्थाप्यते, अन्तस्य च किति अन्वयः तत्र स्थाप्यते अथवा अस्माभिः अवगम्यते। ततश्च लोके तु एतादृशानि तत्र उदाहरणानि अथवा एतादृशाः समासप्रयोगाः असाधवः एव इति अस्माभिः पठितं। तदनन्तरम् उदाहरणानि दृष्टानि। आर्धधातुकस्येड्वलादेः ङणोः कोक्टुक्षरी इत्यादीनि। ततः विशेषः एषः ज्ञातः यत् षष्ठीस्थाने योग इत्यस्य तत्र इत्यादीनां सूत्राणामेव अपवादः भवति। एषः कः? आद्यन्तौ टकितौ इति। न तु तत्र प्रत्ययः परश्च इत्यादीनां। कुतः? पुरस्ताद् अपवादन्यायेन। पुरस्ताद् अपवादाः अनन्तरान् विधीन् बाधन्ते न तु उत्तरान् इति च अस्माभिः कश्चन न्यायः अथवा काचित् परिभाषा अत्र पठिता। तस्याः च इतोपि लाभः अग्रे अस्माभिः तत्र अनुभविष्यते। सद्यः तु सः न्यायः अपि आद्यन्तौ टकितौ इति परिभाषाबलात् अत्र ज्ञातः। अपवादलक्षणं तु सामान्येन भवतां कृते उक्तम् अस्ति। उत्सर्गस्य बाधकं यद्भवति, नाम सामान्यशास्त्रस्य यद्बाधकं भवति सूत्रं तद् अपवादसूत्रमित्युच्यते। विशेषेण लक्षणपूर्वकं तु अग्रे आगमिष्यति अपवादलक्षणं। येन नाप्राप्ते यो विधिरारभ्यते स तस्य अपवादः इति अपवादलक्षणं वयं तत्र अग्रे पठिष्यामः। ततः अस्माभिः अग्रिमं सूत्रं पठितं नैव, एतावत्पर्यन्तमेव अस्माभिः पठितम् आसीत्। अद्य वयम् अग्रिमां परिभाषां पठामः। एतावता अस्माभिः तिस्रः परिभाषाः पठिताः सन्ति। प्रथमा इको गुणवृद्धिः, द्वितीया अचश्च, तृतीया आद्यन्तौ टकितौ इति। अग्रिमा परिभाषा अतीव मुख्या। यद्यपि अस्मिन् परिभाषाप्रकरणे सन्ध्यादिप्रकरणानाम् अवगमनाय, नाम अग्रे आगमिष्यमाणानां प्रकरणानाम् अवगमनाय अतीव मुख्याः परिभाषाः पठिताः वर्तन्ते, सूत्ररूपेण वा अथवा ज्ञापकरूपेण वा अथवा वाचनिकत्वेन वा। परन्तु इमाः सर्वाः अपि परिभाषाः महता यत्नेन अवगन्तव्याः। परिभाषास्वपि मुख्याः, अतिमुख्याः परिभाषाः इमाः भवन्ति। अतः आसाम् अध्ययने अस्माभिः तटस्थबुद्ध्या एकाग्रबुद्ध्या च भाव्यम् इति पुनः पुनः स्मार्यते। अस्तु,
कुतः? यतः तत्र नागेशः वदति परिभाषेन् शेखरे, नाम यथा द्वारस्य देहल्यां स्थापितः दीपः, तद्दीपस्य प्रकाशः समग्रम् अपि वेश्म प्रकाशयति, अभिज्वलयति, नाम सर्वस्मिन् अपि गृहे प्रकाशं करोति। गृहे किं किम् अस्ति, गृहं कथं कथं वर्तते इति अस्माकं स्पष्टता जायते। तद्वद् इमाः परिभाषाः अपि दीपवत् कार्यं कुर्वन्ति। नाम इमाः परिभाषाः विना शास्त्रे अस्माकं प्रकाशः, नाम शास्त्रस्य अवगमनरूपः यः प्रकाशः, तस्य प्रकाशस्य प्राप्तिरेव न भवितुम् अर्हति। अतः इमाः परिभाषाः यत्नेन पठनीयाः। अस्तु, तर्हि अग्रिमा परिभाषा भवति मिदचोन्त्यात् परः। तत्र साक्षात् आद्यन्तौ टकितौ इति सूत्रात् अनन्तरमेव इदं सूत्रं भवति, मिदचोन्त्यात् परः इति। समीचीनं। सूत्रस्य अस्य तत्र पदच्छेदः द्रष्टव्यः। आदौ प्रथमं पदं भवति अत्र मित् इति, द्वितीयं पदं भवति आचाः, तृतीयं पदं भवति अन्त्यात्, चतुर्थं पदं भवति परः। एवं खलु, मित् अचः अन्त्यात् परः इति इमानि चत्वारि पदानि अस्मिन् सूत्रे भवन्ति। विभक्तिनिर्देशं पश्यामः। मित् इति प्रथमाविभक्तेः एकवचने भवति। आचः इति अच् शब्दस्य चकारान्तस्य षष्ठीविभक्तेः एकवचने भवति। मित् इति तु तकारान्तः, प्रथमं पदं यदस्ति तत्र शब्दः तकारान्तः। ततः अन्त्यात्, तत्र अन्त्य इति शब्दात् पञ्चमी विभक्तिः भवति, अन्त्यात् इति। परः, परः इति प्रथमाविभक्तेः एकवचनं भवति। इदानीं समासं पश्यामः। चतुर्षु पदेषु कस्मिन् कस्मिन् पदे समासः अस्ति इति पश्यामः। तत्र मित् इत्यत्र समासः वर्तते। कः समासः अस्ति इति चेत् बहुव्रीहिः समासः अस्ति। कथं विग्रहः? म इत् यस्य सः मित्, एवं रीत्या विग्रहः। बहुव्रीहिसमासः अत्र भवति। ततः अन्ते भवः, अन्त्यः, अन्त्यात् इत्यत्र तद्धितवृत्तिः अस्ति। समासस्तु नास्ति, तद्धितवृत्तिः अस्ति। अन्ते भवः अन्त्यः, तस्मात् अन्त्यात् इति। एतादृशं पदम् अस्माभिः आदिरन्त्येन सहेता इति सूत्रपठनसमये अपि ज्ञातम् आसीत्। अन्त्येन, आदिः अन्त्येन सहेतः, तत्रापि अन्ते भवः अन्त्यः इति यथा तत्र तद्वद् अत्रापि अन्ते भवः अन्त्यः, तस्मात् अन्त्यात् इति। एवं तर्हि अयं पदविभागः अस्माभिः दृष्टः। विभक्तिनिर्देशः, विग्रहश्च दृष्टाः। इदानीं सूत्रार्थं प्रति आगच्छामः। कौमुदीग्रन्थे सूत्रार्थः एवम् उक्तः। पश्यन्तु, पूर्वं तु कथयति अचः इति षष्ठ्यन्तम् इति। तत्र व्याख्यायाम् अहं सामान्येन भवतां कृते सूत्रार्थम् उक्त्वा, सूत्रार्थं बोधयित्वा, सरलतया एकम् उदाहरणं च उपस्थाप्य ततः परं व्याख्यायां प्रवेक्ष्यामः। कुतः? यतः तत्र व्याख्यायां केचन प्रौढग्रन्थोक्ताः विषयाः अपि सन्ति, अपि च
आदौ सूत्रार्थस्य अवगमनं भवतु, तदनन्तरं सूत्रार्थस्य उदाहरणे सङ्गतिः भवतु, ततः परमेव भवन्तः अत्रत्यव्याख्यायां प्रवेष्टुं शक्ष्यन्ति अवगमनपूर्वकम्। यद्यपि सर्वत्र मया तथा न क्रियते, क्वचित् अहं भवतां कृते साक्षात् व्याख्यायाम् अपि प्रवेशयामि, आगच्छन्तु व्याख्यानं पश्यन्तु। परन्तु यत्र विषयः सरलः न भवति अथवा व्याख्यायामेव सरलतया उक्तः भवति, तत्र तु वयं साक्षात् व्याख्यायामपि प्रवेष्टुं शक्नुमः। अत्र यद्यपि विषयः सरलः, यस्य अवगमनं भवति अथवा यैः पठितः अयं विषयः तेषां कृते तु सरलः, परन्तु यैः प्रथमतया वा अथवा कौमुद्याः श्रवणं प्रथमतया क्रियमाणं वर्तते तेषां कृते व्याख्यायां प्रवेशात् पूर्वम् अत्रत्यस्य सूत्रस्य अर्थस्य उदाहरणस्य च सामान्येन परिचयः अपेक्षितः एव। अस्तु, सूत्रार्थं पश्यन्तु। किं कथयति? अचः इति षष्ठ्यन्तम् इति। अस्मिन् विषये व्याख्याता कथयिष्यति। नाम अचः इति पञ्चमी विभक्तिः अपि भवति खलु। अचः इति प्रथमा विभक्तिः अपि भवति, अचः इति द्वितीया विभक्तिः अपि भवति, अचः इति पञ्चमी विभक्तिः अपि भवति, अचः इति षष्ठी विभक्तिः अपि भवति। परन्तु अत्र अचः इति षष्ठ्यन्तम् एव अस्ति इति अत्र स्पष्टीक्रियते आदौ। कुतः अत्र षष्ठ्यन्तम् एव अपेक्षितं? नाम षष्ठी विभक्तेः एकवचने एव अत्र अचः इति अपेक्षितम् इति चेत् तद्विषये वयम् अचिरेण स्पष्टतां प्राप्स्यामः। भवतु, सूत्रार्थं पश्यन्तु। अचां मध्ये, नाम षष्ठ्यन्तं यत् पदं वर्तते अचः इति, ततः एव अयम् अर्थः लब्धः। नाम अचः ये सन्ति तेषु इत्यर्थः। नाम अचां मध्ये इति निर्धारणषष्ठी अत्र अस्ति। तादृशनिर्धारणषष्ठीवशात् एतादृशः अर्थः लभ्यते इति व्याख्यायां ससूत्रं वक्ष्यते। अस्तु, तर्हि अचां मध्ये यः अन्त्यः, नाम कश्चन शब्दः वर्तते, तस्मिन् शब्दे केचन अचः वर्तन्ते। समीचीनं। तेषु अचवर्णेषु, अचः अस्माभिः ज्ञायन्ते स्वराः इति, तेषु अचवर्णेषु यः अन्तिमः अच् अस्ति, एवं खलु, तद्विषये अत्र उच्यमानं वर्तते। अचां मध्ये यः अन्त्यः, बहुषु अचवर्णेषु यः अन्तिमः अचवर्णः भवति, तस्मात् परः तस्य एव अन्तावयवः मित् स्यात् इत्युच्यते। तस्मात् परः तस्य एव अन्तावयवः इत्युक्तम्। नाम तत्र कश्चन शब्दः वर्तते अथवा किञ्चन प्रातिपदिकं वर्तते। तर्हि तस्मिन् प्रातिपदिके आदौ तु अस्माभिः इदं द्रष्टव्यम्, अस्मिन् प्रातिपदिके कति अचः वर्तन्ते, कति स्वराः वर्तन्ते इति। अस्य अहं सरलतया एकम् उदाहरणं भवतां पुरतः उपस्थापयामि। तस्मिन् उदाहरणे एतत् सूत्रं सामान्येन तत्र सङ्गतीकृत्य दर्शयामि। वारिणि अथवा वारीणि इति वा, तत्र मूलशब्दः भवति वारि, ह्रस्व इकारान्तः सः शब्दः भवति। वारि शब्दात् प्रथमा विभक्तेः बहुवचने
वारीणि इति रूपं वयं साधयामः। तत्र वारि इति शब्दात् जस् प्रत्ययः भवति। सु औजस् अम् औक्षस् सुप्तिङन्तं पदमिति सूत्रपठनवेलायाम् एतेषाम् एकविंशतेः प्रत्ययानाम् अस्माभिः श्रवणं कृतमासीत्, भवन्तः स्मरेयुः। एवञ्च प्रथमाविभक्तेः बहुवचने कः प्रत्ययः आयाति इति चेत् जस् इति प्रत्ययः आगच्छति। तस्य स्थाने शि इति आदेशः भवति। जस्सशो शि, तस्य इ इत्येव अवशिष्यते, शकारस्य इतसंज्ञा भवति। का स्थितिः जायते? वारि इ। इदानीं वारि इ इत्यवस्थायां नुमागमः भवति। तत्र इकोचि विभक्तौ इति एकं सूत्रम् अस्माभिः अजन्तनपुंसकलिङ्गाधिकारे पठिष्यते। तेन किमुच्यते? अचिविभक्तौ परतः, नाम तादृशी विभक्तिः यः अजादिः भवति। यथा जस् इति विभक्तिः अजादिः वर्तते। कुतः? जकारस्य अनुबन्धलोपात् परं किम् अवशिष्यते? अस् इति अवशिष्यते। अतः तादृश अचिपरतः तत्र वारि शब्दः यः वर्तते तस्य नुमागमः उच्यते। नुम् अस्ति मित्। कीदृशः अस्ति? मित्। तस्य न इत्येव अवशिष्यते। वारि न इत्येव, नाम मकारः यः अस्ति तस्य हलन्त्यम् इत्यनेन इतसंज्ञा भवति, तस्य लोपः इत्यनेन लोपः भवति। उकारः तत्र उच्चारणार्थः, न इत्येव अवशिष्यते। परन्तु अवधानं भवतु, एषः नुम् मित् अस्ति। अतः वारि इ इत्यवस्थायाम् इ कुतः आगतः? जस् स्थाने विहितः आसीत् शि इति रूपेण। तत्र शकारस्य इतसंज्ञा जाता, इ इत्येव तत्र अवशेषः भवतु। ततः परम् एषः नुम् कस्य उक्तः? वारि इत्यस्य उक्तः। समीचीनम्। इदानीं वारि इत्यत्र अयं नुम् क्व आगत्य तिष्ठेत् इति अस्ति विषयः। तत्र वयं पश्यामः, सूत्रार्थं पश्यन्तु। अचां मध्ये यः अन्त्यः, वारि इत्यत्र अन्त्यः अच् कः अस्ति इति चेत् रेफात् परः यः इ वर्णः वर्तते सः अन्त्यः अच् अस्ति। अपरः अपि एकः अच् वर्तते, वकारात् परः यः आ इति वर्णः वर्तते सः। अतः वारि इत्यस्मात् शब्दात् अस्य शब्दस्य नुमागमः यदि कर्तव्यः तर्हि अन्तिमः अच् आदौ सर्वप्रथमतया अस्माभिः द्रष्टव्यः। वयं पश्यामः वारि इत्यत्र इ इति अन्तिमः अच् अस्ति। इदानीं सूत्रार्थं प्रति आगच्छन्तु। अचां मध्ये यः अन्त्यः तस्मात् परः, नाम तस्मात् परः नाम तस्मात् परे, तस्य एव अन्तावयवः, नाम तस्य अचः एव, कः सः अन्त्यः अच्? इ। तस्मात् परे आगत्य तिष्ठति, पुनः च तस्य एव अवयवः, अवयवः नाम अङ्गं, तस्य एव अङ्गं भूत्वा तिष्ठति सः नुम्। अतः नुम् अत्र मित् अस्ति अस्माकं सविधे। सः मित् अस्ति इति कारणात् मिदचोन्त्यात् परः इति परिभाषायाः तत्र कारणात् वारि इत्यत्र यः अन्त्यः अच् वर्तते इ, तस्मात् परः अपि च तस्य एव अवयवः सन् एषः अच् तत्र तिष्ठति। क्षन्तव्य, एषः नुम् तत्र तिष्ठति। अतः का स्थितिः जायते? वारि न इ। तदनन्तरं तत्र सर्वनामस्थाने चासम्बुद्धौ इत्यनेन
सुप्रत्यये परतः वारिन् इत्यत्र न इत्यस्मात् पूर्वं यः इ अस्ति तस्य दीर्घः भवति, एवं खलु। वारीन् इ इति स्थितिः जायते। वारिनि किं वारिनि इति लभ्यते। वारिनि इत्यवस्थायां सूत्रम् अग्रे पठिष्यते अस्माभिः। अटकुवाङ्नुं व्यवायेपि इत्यनेन वारिनि इत्यत्र नकारस्य णकारः भवति। वारीणि, क्षन्तव्य, वारिनि इति न, वारीणि इति रूपं सिद्धं भवति। समीचीनं। तर्हि इदं प्रयोजनं वर्तते मिदचोन्त्यात् परिभाषायाः। नाम वारिणि इत्यत्र वारि इ इत्यवस्थायाम् एषः नुं क्व भवतु अनीमः जायते। टितां विषये तु उक्तम् आद्यवयवाः एते भवन्ति, कितां विषये अपि उक्तम् एते अन्तावयवाः भवन्ति इति। परन्तु मितः ये सन्ति ते क्व तिष्ठेयुः आगत्य। ते पूर्वं वा अन्ते वा उपरि वा अधः वा तेषां गतिः क्व इति चेत् तत्र उच्यते मिदचोन्त्यात् परः इति। अचां मध्ये यो अन्त्यः तस्य एव अन्तावयवः। किमुक्तम्? अचां मध्ये यो अन्त्यः तस्मात् परः तस्य एव अन्तावयवः मित् स्यात् इत्युच्यते। अतः अत्र भवद्भिः दृष्टमेव वारि इत्यस्य तत्र नुम् इति उक्तः, स च नुम् मित् अस्ति। अतः सः वारि इत्यत्र यः अन्त्यः अच् तस्मात् परः आगत्य तस्य एव अन्तावयवत्वेन, तस्य एव अवयवत्वेन सः मित् तत्र तिष्ठति। अतः वयं वारिणी इति रूपं साधयामः। समीचीनम्। एकम् इतोपि उदाहरणं पश्यन्तु। भिनत्ति इति किञ्चन उदाहरणं। किमस्ति उदाहरणं? भिनत्ति। तत्र धातुः भवति भिदिर्छेदने इति। तत्र भिद् इति धातोः तिप् इति प्रत्ययः भवति। भिद् तिप्। इदानीं भिद् इत्यत्र विकरणप्रत्ययः कश्चन विधीयते। स च विकरणप्रत्ययः भवति श्नम्। कः भवति? श्नम्। श्नमः न इत्येव अवशिष्यते। अकारसहितः न इति अवशिष्यते। तत्र शकारस्यापि इतसंज्ञा भवति। केन? लशक्वतद्धिते। अपि च तत्र विद्यमानः यः अपरः वर्णः मकारः तस्यापि इतसंज्ञा भवति। किम् अवशिष्यते? न इति अवशिष्यते। न अ न इति अवशिष्यते। ततः तत्र श्नम् अस्ति मित् इति वयं जानीमः। तेन मिता क्व आगत्य भाव्यं, क्व तेन आगत्य स्थातव्यम् इति तत्र उच्यते विषयः। तन्नाम अस्माभिः सूत्रार्थः दृष्टः। अचां मध्ये यः अन्त्यः तस्मात् परः तस्य एव अन्तावयवः भवति मित् इति। तर्हि स्थितिः का अस्ति अस्माकं सविधे? अस्माभिः धातुः कः स्वीकृतः? भिदिर्। भिदिर् इत्यत्रापि इर् इत्यस्य लोपः भवति। काचित् किमपि वार्तिकं तत्र अस्ति। इर् इति संज्ञा वाच्या। तर्हि भिदिर् इत्यत्र इर् इत्यपि गच्छति। किम् अवशिष्यते? भिद् इति अवशिष्यते। तर्हि भिद् ति श्नम् इति क्रियते। श्नम् कस्य उक्तः वर्तते? रुधादिभ्यः श्नम्। नाम रुधादिगणे पठिताः सन्ति ये धातवः तेभ्यः श्नम् भवति इत्युच्यते। परन्तु अयं तु मित्। अथ मित्वात् अत्र यः धातुः स्वीकृतः वर्तते अस्माभिः भिद् धातुः, सः भिद् धातुः
रुधादि अस्ति, नाम रुधादिगणे पठितः, अतः तस्य भिद् धातोः अत्र श्नम् उच्यते। तस्मिन् श्नमः प्रवृत्तिः यदि वक्तव्या तर्हि अस्माभिः तत्र अन्त्यः अच् द्रष्टव्यः। भिद् इति धातौ अन्तिमः अच् कः इति द्रष्टव्यम्। भिद् ति इत्यवस्थायां वयं पश्यामः भिद् इत्यत्र तु एकः एव अच् अस्ति, सः कः? भकारोत्तरवर्ती ईकारः, ह्रस्व इकारः। अतः एकः एव अच् दृश्यते इति चेत् एकः अच् यत्र दृश्यते सः एव अन्त्यः इति मन्यते। कुतः? यतः तत्र अन्यः अन्त्यः कोऽपि नास्ति। न्यूनातिन्यूनं द्वौ वा भवतः स्म यदि वक्तुं शक्यते एषः अन्त्यः अस्ति, परन्तु द्वौ अपि न स्तः। परन्तु यत्र एकः एव अच् भवति, यस्मिन् शब्दसमुदाये अथवा धातुरूपसमुदाये, तत्र स एव अन्त्यः भवति। अतः अत्र भिद् इत्यत्र भी इत्येतस्मात् अनन्तरं यः श्नम् अस्ति सः आगत्य तिष्ठति। अतः भी न, श्नमः किम् अवशिष्यते? न इति अकारसहितः अ। भी न ति, क्षन्तव्य, भी न द ति धातोः भिद् इत्यस्य दकारः अपि तथैव स्थातव्यः खलु। भी अपि च द, अनयोः मध्ये अत्र श्नम् भवति। अतः भी न ति, भी न दति इति, भी न दति, भी न दति इत्यवस्थायां तत्र भिद् इत्यत्र नाम नकार नुमः अग्रे यः द वर्णः वर्तते तस्य चर्त्वं भवति। चर्त्वेन, खरिच इति चर्त्वेन तस्य स्थाने त इत्येव आगच्छति। अतः भी न तति मेलनेन भिनत्ति, एवं खलु, नाम तत् भेदनं करोति इत्यर्थः। अतः भिनत्ति इति प्रयोगः सिद्ध्यति। तर्हि भवन्तः पश्यन्तु अत्रापि कथं श्नम् आगत्य तिष्ठति इति। नाम अन्त्यः अच् अपेक्षितः, तस्मात् परः पुनः तस्य एव अवयवरूपः भवति अन्त्यः अच् इति अस्माभिः द्रष्टव्यं भवति। ततः आम्, एतावता तु अस्माभिः सूत्रार्थः पठितः दृष्टः। अधुना वयं व्याख्यां प्रवेक्ष्यामः। सूत्रार्थः पठितः, सामान्येन उदाहरणद्वयमपि दृष्टं। मितः कथम् आगत्य क्व च तिष्ठन्ति इत्यपि अस्माकं स्पष्टता सामान्येन जाता। सूत्रार्थस्यापि सामान्यः अर्थः, नाम सूत्रार्थे किम् उच्यमानम् अस्ति इति एष विषयस्तु अस्माकं स्पष्टः भवत्येव। परन्तु ततः इदानीं व्याख्यायां ये विशिष्टाः विचाराः उक्ताः सन्ति ते विचाराः सन्ति अस्माभिः द्रष्टव्याः। अस्तु, किं कथयति व्याख्याता इति चेत् मिदचोन्त्यात् परः कथयति मकारः इत् यस्य सः मित्। अग्रे पश्यन्तु, अन्त्यात् अचः परः भवति इत्यर्थे शेमुचादीनाम् इत्यादौ इदं न प्रवर्तेत। अस्माभिः सूत्रस्य अर्थः सामान्यतया चर्चितः, उदाहरणे अपि सङ्गतिः दृष्टा। अस्माभिः दृष्टं मित् यस्य उक्तः भवति तस्य एव तस्मिन् अन्तिमः यः अच् तस्मात् परः तस्य एव अवयवः, नाम यस्य उक्तः भवति तस्य एव अवयवः। अवयवः नाम अङ्गं भवति सः मित्। तर्हि एवं रीत्या सूत्रार्थं न कृत्वा सूत्रार्थम् एवं कुर्मः। कथं कुर्मः? व्याख्यातारं पश्यन्तु। अन्त्यात् अचः परः भवति इत्यर्थे, नाम एषः यः मित् अस्ति सः अन्त्यः यः अच् तस्मात् परः भवतु इति अर्थं कुर्मः। अपि च उपरि यः अर्थः कृतः अस्ति तस्मिन् अर्थे एवं रीत्या कृते च अर्थे भेदं पश्यन्तु।
उपरि उक्तम् अन्त्यः यः अच् तस्मात् परः तस्य एव अन्तावयवः मित् भवति इत्युक्तम्। एवं खलु? अत्र किम् उच्यमानमस्ति नाम अन्त्यात् अचः परः इत्येव यदि अर्थं कुर्मः तर्हि शेमुचादीनाम् इत्यादौ अस्य प्रवृत्तिः एव न स्यात्, इत्यादौ न प्रवर्तेत। शेमुचादीनाम् इत्यस्य उदाहरणमेकं कथयामि। मुञ्चति, भिनत्ति इति एतत् सदृशमेव उदाहरणमस्ति। तत्र मुच धातुः तिप् प्रत्ययः नुं भवति। मुञ्चति इति मुचादयः ये सन्ति धातवः तेषां नुं भवति। तर्हि मुच धातोः नुम् उच्यते। मुच इत्यस्मिन् धातौ वयं पश्यामः यत् अन्त्यः यः वर्णः वर्तते सः अन्त्यः वर्णः नाम अन्ते भवः अन्त्यः वर्णः कः अस्ति अत्र? मुच इत्यस्य च इति वर्णः अन्त्यः वर्णः अस्ति। तर्हि अस्य अन्त्यस्य वर्णस्य तत्र अच्त्वं नास्ति, नाम अयम् अन्तिमः वर्णः अच् नास्ति। एवं तर्हि एषः अन्तिमः वर्णः अच् नास्ति इति कृत्वा तत्र शेमुचादीनाम् इत्यनेन नुं न भवितुमर्हति। नुं यदि न भविष्यति तर्हि मुञ्चति इति रूपम् अपि न भविष्यति। कुतः? यतः यदि एवं रीत्या वयं मिदचोन्त्यात् इति परिभाषायाः अर्थं कुर्मः, कथम् अर्थं कुर्मः? व्याख्यायां पश्यन्तु, अन्त्यात् अचः परः नुं भवति इति। तर्हि यत्र यत्र कस्मिंश्चित् शब्दसमुदाये अन्त्यः अच् भवति, यथा वारि इत्यत्र अस्माभिः दृष्टं, तस्मात् परः आगत्य नुं भविष्यति। तर्हि वारीणि इत्यादयः प्रयोगाः तु सेत्स्यन्ति, परन्तु मुञ्चति इत्यादयः प्रयोगाः न सेत्स्यन्ति, भिनत्ति इत्यादयः प्रयोगाः अपि न सेत्स्यन्ति। तर्हि तत्र मुच् इति धातौ तु अन्त्यः अच् नास्ति। अन्त्यः कः अस्ति? तत्र व्यञ्जनम् अस्ति, स च कः? च इति वर्णः, व्यञ्जनवर्णः तत्र वर्तते। एवं तर्हि तत्र सूत्रार्थः एवं रीत्या कर्तव्यः। कः? अचां मध्ये यः अन्त्यः तस्मात् परः तस्य एव अन्तावयवः नुं भवति। एवं चेत् वयं पश्यामः तत्र मुच् इत्यत्र अन्त्यः अच् कः? मकारोत्तरवर्ती उ इति अच्, अन्त्यः अच् भवति। कुतः? सः तु एकः एव अस्ति इति चेत् सः एकः एव आदिः भवति, स्वस्य एव सः मध्यः अस्ति, स्वस्य एव च अन्त्यः वर्तते इति। व्यपदेशिवदेकस्मिन् इति कश्चन न्यायः अस्ति। व्यपदेशिवद्भावेन सः स्वस्य अन्त्यः भवति इति। यत्र एकः एव कश्चन भवति तर्हि स एव एकः, स एव प्रथमः, सः एव द्वितीयः अथवा मध्यस्थः अथवा स एव अन्त्यः। अतः इति न्यायः अस्ति एकः, वयं पठिष्यामः अग्रे। आद्यन्तवदेकस्मिन् इति सूत्रमपि अस्ति, तत् पठिष्यामः, तेन ज्ञास्यते। एवं तर्हि अत्र मुच् इत्यत्र यः वर्तते उकारः तस्मात् परः तस्य एव अवयवत्वेन आगत्य नुं तिष्ठति। केन? शेमुचादीनाम् इत्यनेन। अतः का स्थितिः जायते? मु न, नुमः कः अवशिष्यते? न, व्यञ्जनरूपः न केवलः। मु न च शप् मध्ये आगच्छति, शपः अवशिष्यते, अति। नकारस्य तत्र नश्चापदान्तस्य झलि इत्यनेन अनुस्वारः भवति, अनुस्वारस्य यै परसवर्णः इत्यनेन परसवर्णः भवति, ञ इति आगच्छति। अतः मु ञ च ति, मुञ्चति, मु ञ च अति, मुञ्चति इति प्रयोगः सिद्धः भवति। समीचीनम्। अत्र भिनत्ति इत्यादौ अपि एषा एव गतिः, या मया
यद् मया द्वितीयम् उदाहरणं दृष्टमासीत् खलु, तदपि अत्र अस्यां पङ्क्तौ स्वीकर्तुं शक्यते। अन्त्यात् अचः परः नाम अन्त्यात् परः नाम अन्त्यः यः अच् तस्मात् परः नुम् भवति इति यदि अर्थः स्वीक्रियेत, तर्हि भिद् धातौ अपि अन्त्यः यः वर्णः सः अच् क्व वर्तते, सः अन्त्यः नास्ति खलु, सः तु द वर्णः वर्तते, व्यञ्जनरूपः वर्तते। अतः अत्र नुमेव न स्यात्। तर्हि तत्र उच्यते, सूत्रार्थः एवं क्रियते, अन्त्यात् नाम अन्त्यः यः अच् नाम अचां मध्ये यः अन्त्यः अच् तस्मात् परः तस्य एव अवयवः भवति कः, मित् इत्यर्थः। तेन मुञ्चति, वारिणि, भिनत्ति सर्वाणि अपि रूपाणि सिद्धानि भवन्ति इत्यर्थः। समीचीनम्। अग्रे कथयति, तत्र अन्त्यस्य अचः अभावात् इति। नाम अन्त्यात् अचः परः भवति कः, मित् इति यदि अर्थः क्रियते, तर्हि शेमुचादीनाम् इत्यादौ इदं न प्रवर्तेत। किं न प्रवर्तेत? मिदचोन्त्यात् परः इति सूत्रम्, इति एतत् सूत्रं न प्रवर्तेत। तत्र कारणमुक्तं खलु, तत्र अन्त्यस्य अचः अभावात् नाम अन्त्यः यः अच् अस्ति सः तत्र तस्य अभावः भवति एवं रीत्या सूत्रार्थे क्रियमाणे इति। कथं रीत्या? अन्त्यात् अचः परः नुम् भवति, परन्तु यः सूत्रार्थः अस्माभिः दृष्टः, अचां मध्ये यः अन्त्यः तस्मात् परः तस्य एव अन्तावयवः मित् स्यात्, तथा एवं रीत्या सूत्रार्थे कर्तव्ये तु तत्र मुच् वा भवतु, भिद् वा भवतु, वारि वा भवतु, कीदृशो वा शब्दः भवतु, तस्मिन् अस्माभिः इदं परिशीलनीयम्। अत्र अन्तिमः अच् कः वर्तते, तस्मात् अनन्तरं व्यञ्जनं भवतु नाम चिन्ता नास्ति, परन्तु अन्तिमः अच् कः वर्तते तस्य एव नुमागमः भवति, तस्मात् परः तस्य एव अन्तावयवत्वेन नुम् आगत्य तिष्ठति इत्यर्थः। अस्तु, इदानीं यः सूत्रार्थः कृतः खलु, अचां मध्ये यः अन्त्यः इति, तत्र अचां मध्ये इति अर्थः कुतः लब्धः? यतः सूत्रात् अन्त्यात् अचः परः अयमपि अर्थः खलु लभ्यते। तर्हि अचां मध्ये यः अन्त्यः अच् इति एष सूत्रार्थः कुतः लब्धः? तदर्थम् अग्रे कथयति व्याख्याता। पश्यन्तु, अत आह नाम शेमुचादीनाम् इत्यादिषु तत्र मिदचोन्त्यात् परः इत्यस्य परिभाषासूत्रस्य प्रवृत्तिः न स्यात्। यदि अन्त्यात् अचः परः मित् भवति इति सूत्रार्थः क्रियेत, अतः तत्र युक्तिः प्रदर्श्यते। अत आह किम् आह, अच् इति षष्ठ्यन्तम् इति मूले उक्तम्, अचः इति षष्ठ्यन्तं नाम तत्र षष्ठीविभक्तिः वर्तते, परन्तु कस्मिन् अर्थे तत्र षष्ठीविभक्तिः विहिता अस्ति तद् उच्यते। यतश्च निर्धारणम् इत्यनेन इति शेषः। मिदचोन्त्यात् परः इत्यत्र अचः इति या षष्ठी उक्ता सा षष्ठी निर्धारणषष्ठी वर्तते। समीचीनम्। यतश्च निर्धारणम्, एतेन निर्धारणे गम्यमाने षष्ठी विभक्तिः अपि भवति, सप्तमी अपि भवति। यथा पुरुषाणां रामः श्रेष्ठः, एवं षष्ठी अपि भवितुम् अर्हति। पुरुषाणां रामस्य खलु निर्धारणं क्रियमाणं वर्तते, केषु पुरुषेषु, अतः षष्ठी भवति निर्धारणे गम्यमाने। पक्षे सप्तमी अपि भवति। पुरुषेषु रामः श्रेष्ठः इत्यपि वक्तुं शक्नुमः। तद्वत् अत्रापि सप्तमी अपि भवितुम् अर्हति, षष्ठी अपि भवितुम् अर्हति। मिदचि अन्त्यात् परः इत्यपि वक्तुं शक्यते, मिदचः अन्त्यात् परः इत्यपि वक्तुं शक्यते। अर्थस्तु समानः। ऋषिः तत्र स्वतन्त्रः, सः सप्तमीं स्वीकुर्यात् अथवा षष्ठीं स्वीकुर्यात्। सः निर्धारणषष्ठीम् अत्र स्वीकृतवान्। ततः अयम् अर्थः आगच्छति, नाम अचां मध्ये यः अन्त्यः, तत्र कस्य निर्धारणं क्रियते?
अन्त्यस्य निर्धारणं क्रियते। केषु निर्धारणं क्रियते? स्वरेषु नाम अच्वर्णेषु निर्धारणं क्रियते। अच्वर्णेषु अपि यः अन्त्यः अच् भवति तस्य निर्धारणं क्रियते। तस्मात् परः तस्य एव अन्तावयवः अच् भवति इति तत्र मिदचोन्त्यात् परः इत्यस्य सूत्रार्थः एवं निर्धारणषष्ठीम् आदाय स्वीक्रियते। अतः एतादृशः अपेक्षितः सूत्रार्थः अस्माकं सविधे लभ्यते। अग्रे कथयति व्याख्याता, अचः इति एकत्वम् अविवक्षितम् इति। नाम एकत्वम् अविवक्षितम् अस्ति अत्र। नाम अचः इति एकवचनं प्रयुक्तम्, अतः तत्र कस्यचित् एकस्य एव अचः अयं विषयः इति चेत् तादृशः नाम एकः एव कश्चन अच् अत्र न ग्राह्यः। कुतः? यतः निर्धारणं यद्वर्तते, एकः एव यदि अच् क्वापि वर्तते तर्हि तत्र कस्य निर्धारणं कर्तव्यं? निर्धारणाय द्वौ वा अथवा बहवः वा अचः अपेक्षिताः वर्तन्ते किल? तेषु अचवर्णेषु एव निर्धारणं सम्भवति। अतः वस्तुतः अत्र एकत्वम् अविवक्षितं वर्तते। नाम एकत्वम् एव विवक्षितम् इति नास्ति। अत्र अचवर्णानां नाम स्वराः ये वर्तन्ते तेषाम् अधर्मं पुरस्कृत्य, नाम तेषाम् अच्त्वं पुरस्कृत्य अत्र एकवचनं प्रयुक्तं वर्तते। नाम अच् प्रत्याहारगताः वर्णाः अत्र विवक्षिताः वर्तन्ते। ते तु बहवः सन्ति इति कृत्वा तत्र बहूनाम् अचामेव ग्रहणम् अत्र कर्तव्यम्। अभिप्रायः एषः। नाम अचः इति दृष्ट्वा भवन्तः एकः एव अच् कस्मिंश्चित् प्रातिपदिके अपेक्षितः भवति इति न शङ्कन्तां। परन्तु तत्र अच् इत्यनेन अच् इत्यत्र यत् एकवचनम् अस्ति तद् एकवचनम् अविवक्षितम् एव अस्ति। वस्तुतः तत्र बहूनाम् अचाम् एव अभिप्रायः वर्तते। बहवः एव अचः अच् प्रत्याहारस्थवर्णान् आदाय अत्र विवक्षिताः वर्तन्ते। सः एकः एव अच् वारद्वयमपि कस्मिंश्चित् शब्दे भवितुम् अर्हति, अथवा भिन्नाः भिन्नाः अचः अपि कस्मिंश्चित् शब्दे भवितुम् अर्हन्ति। यथा वारी इत्यत्र आ अपि च इ इति अच् द्वयं वर्तते। अतः तयोः अन्त्यस्य अस्माभिः निर्धारणं क्रियते। अतः तस्मात् परः तस्य एव अवयवरूपः नुम् मित् आगत्य तिष्ठति। म इति यस्य सः मित्। आम्, यत्र तु मुच् भिद् इत्यादिषु एकः एव अच् अस्ति तत्र व्यपदेशीवद्भावेन सः स्वस्य एव अन्तिमः भवति इत्यपि काचित् व्यवस्था अस्ति। तां व्यवस्थां वयम् अग्रे द्रक्ष्यामः। तदाह व्याख्याता कथयति अग्रे। तदाह नाम तत् आह। किम् आह? तत् कथयति। किं कथयति इति चेत् अचां मध्ये इत्यादिना अन्तावयवः इति सूत्रार्थः अस्माभिः दृष्टः एव। अचां मध्ये यो अन्त्यः तस्मात् परः तस्य एव अन्तावयवः मित् स्यात् इति च अस्माभिः दृष्टम् एव। तत्र कथयति अन्तावयवः इति सूत्रार्थः कुतः लब्धः? अन्तावयवः भवति नाम तस्य एव अन्ते आगत्य तिष्ठति, पुनः तस्य एव अवयवरूपः भवति, नाम तस्य एव अङ्गरूपः भवति इति तत्र कथमिदं लभ्यते इति चेत् तत्र कथयति एतच्च आद्यन्तौ इत्यतः अन्तग्रहणानुवृत्त्या लभ्यते। अन्तावयवः इति अर्थः खलु कृतः सूत्रार्थे, परन्तु अन्तशब्दस्तु मिदचोन्त्यात् परः इत्यस्मिन् सूत्रे न दृश्यते। तत्र तु अन्त्य इति शब्दः दृश्यते, न तु अन्तशब्दः। अपि च अन्तावयवः इति चर्चा अथवा इति तत्र अन्तशब्दः न प्रयुक्तः वर्तते। क्व? मिदचोन्त्यात् परः इत्यत्र। समीचीनं। तत्र तु अन्त्य इत्युक्तं। तत्रापि अचां मध्ये यः अन्त्यः नाम
सूत्रार्थे पश्यन्तु अचां मध्ये यः अन्त्यः एतावत्पर्यन्तम् अन्त्यशब्दस्य सूत्रे उक्तस्य अन्त्यशब्दस्य विनियोगः जातः भवति परन्तु पश्चात् यदुक्तं तस्मात् परः तस्य एव अन्तावयवः तर्हि अन्तावयवः इति अयम् अर्थः कुतः लभ्यते तस्य स्पष्टतां कुर्वन् अस्ति व्याख्याता किं कथयति तत्र कथयति अन्तावयवः इति नाम अयमर्थः कुतः लभ्यते तद् अग्रे कथयति एतच्च आद्यन्तौ इत्यतः नाम गतसूत्रं यद्वर्तते साक्षात् किम् आद्यन्तौ टकितौ इत्यतः नाम एतस्मात् सूत्रात् तस्मिन् सूत्रे अपि आद्यन्तौ इति यत् पठितं ततः अन्तग्रहणानुवृत्त्या लभ्यते नाम ततः अन्त इत्यस्य अनुवर्तनम् अत्र कुर्मः अतः अस्य लाभः भवति नाम लाभः नाम अस्य प्राप्तिः अत्र भवति अनुवृत्त्या समीचीनम् अग्रे कथयति आद्यन्तशब्दैकदेशस्य अन्तशब्दस्य तन्मात्रे स्वरितत्वप्रतिज्ञाबलेन अनुवृत्तिसम्भवात् इति अस्याः पङ्क्तेः आशयं कथयामि तत्र नाम अस्माभिः आद्यन्तौ इति एकस्मात् पदात् केवलस्य अन्त इत्यस्य एव अनुवर्तनम् अत्र स्वीक्रियते अथवा एकस्य एव अनुवर्तनम् अत्र भवति इति उच्यते वा न वा तत्र समग्रं पदम् अस्ति खलु आद्यन्तौ इति तस्य समग्रस्य एव अनुवृत्तिः कथं भवति समग्रस्यापि अनुवर्तनं किमर्थं न भवति इति कथम् आद्यन्तौ इति समग्रे पदे नाम समस्तपदं यद् वर्तते आद्यन्तौ तस्य एकदेशस्य एव अनुवर्तनं कथं भवति तत्र एकः न्यायः भवति एकयोगनिर्दिष्टानां सह वा प्रवृत्तिः सह वा निवृत्तिः इति नाम सूत्रे ये एकयोगनिर्दिष्टाः भवन्ति नाम आद्यन्तौ एवं रीत्या एकपदत्वेनैव अत्र आदिशब्दः अन्तशब्दः पठितः वर्तते तर्हि आद्यन्तौ इत्यस्य प्रवृत्तिः यदि भवति तर्हि सः एव भवति नाम उभयोः नाम तत्र आदि अन्त इत्यनयोः यः अन्तर्भावः आद्यन्तौ इत्यस्मिन् पदे वर्तते अतः तयोः उभयोः सह एव प्रवृत्तिः भवति सह एव निवृत्तिः भवति अर्थात् अनयोः यदि अनुवर्तनं भवेत् तर्हि उभयोः अपि भवेत् कस्मिंश्चित् एकस्मिन् पदे विद्यमानः यः एकदेशः वर्तते सः एकदेशः अनुवृत्तितया न लभ्येत कुतः एकयोगनिर्दिष्टानां सह वा प्रवृत्तिः सह वा निवृत्तिः नाम एकस्मिन् सूत्रे एकपदत्वेन ये निर्दिष्टाः वर्तन्ते तस्मिन् एकपदेन विद्यमानाः ये सन्ति यथा अत्र आदिः अपि अस्ति अन्तः अपि अस्ति तयोः उभयोः अपि तत्र अनुवर्तनं भवेत् इति एवं खलु तथा चेत् आदि इत्यस्यापि अत्र अनुवृत्तिः स्यात् परन्तु तथा न भवति आद्यन्तु एतस्मात् केवलः अन्तशब्दः एव अत्र स्वीक्रियते आद्यन्तौ टकितौ एतस्मात् आदिशब्दः अत्र न स्वीक्रियते कुतः न स्वीक्रियते तत्र अपरः कश्चन न्यायः कः क्वचिदेकदेशोऽप्यनुवर्तते अग्रे पठिष्यामः वयं क्वचित् एकदेशस्यापि अनुवर्तनं भवति नाम गतसूत्रेभ्यः समग्रम् अपि पदम् अनुवर्तेत एवं खलु यथा हलन्त्यमिति सूत्रं प्रति उपदेशे अन्त्यम् इत् इमानि पदानि अनुवर्तन्ते तद्वदत्रापि आद्यन्तौ इति एकमेव पदम् अस्ति तत् पदं समग्रम् अपि कुतः नानुवर्तेत
इति चेत् न अनुवर्तते, परन्तु आद्यन्तौ इत्यस्य एकदेशः एव अत्र अनुवृत्तितया लभ्यते। कः सः? अन्त इति। अतः अन्त इत्यस्य अनुवर्तनमेव अत्र भवति। आदि इत्यस्य न भवति। कुतः? क्वचित् एकदेशोऽप्यनुवर्तते, नाम क्वचित् अस्माकीनाम् अपेक्षां दृष्ट्वा कश्चन एकदेशः एव अनुवर्तते। आद्यन्तौ इति एकं पदं वर्तते, तस्य पदस्य एकदेशः वर्तते अन्त इति, अतः तस्य एव अत्र अनुवर्तनं भवति। तच्च व्याख्यानानुसारं भवति, अपि च अपेक्षानुसारं भवति। इदानीम् अत्र अग्रे तन्नाम अस्माकं कृते इदं गतसूत्रात् आद्यन्तौ इति यत् पदं वर्तते, इदं पदं, तस्मात् सूत्रात् आदि इत्यस्य अनुवर्तनस्य अपेक्षा नास्ति, यतः आदिः इत्यस्यापि अनुवर्तनं मिदुचोन्त्यात् परः इति सूत्रं प्रति भविष्यति, तर्हि अनिष्टः प्रयोगः लब्धः भविष्यति, अथवा अनिष्टा व्यवस्था भविष्यति, दुष्टा व्यवस्था भविष्यति। सा अनिष्टा व्यवस्था का इति अग्रे स्पष्टी भविष्यति। अतः तत्र अन्तशब्दः यः वर्तते तस्य एव अनुवर्तनं भवति, नाम आद्यन्तौ इत्यत्र विद्यमानस्य एकदेशस्य एव अनुवर्तनम् अत्र भवति। समीचीनम्। अतः अन्तावयवः इति अर्थः सूत्रार्थे लभ्यते। कथम्? अचां मध्ये यः अन्त्यः तस्मात् परः तस्य एव अन्तावयवः इति। यथा अस्माभिः गतसूत्रे तत्र आद्यन्तौ टकितौ नाम टित्कितौ यस्योक्तौ तस्य क्रमात् आद्यन्तावयवौ स्तः इति यथा सूत्रार्थः कृतः, तत्र आद्यवयवः भवति इत्यपि अर्थः लभ्यते, परन्तु अत्र तु अन्तावयवः भवति इत्येव तत्र अर्थः लभ्यते। कुतः? आद्यन्तौ इत्यस्मात् अन्त इत्यस्य एव अनुवर्तनवशात् इति। समीचीनम्। अतः पुनः पश्यन्तु अत्र पङ्क्तिं किं कथयति। एतच्च आद्यन्तौ इत्यतः अन्तग्रहणानुवृत्त्या लभ्यते। सत्यम्। अग्रे पश्यन्तु। आद्यन्तशब्दैकदेशस्य नाम आद्यन्तौ इत्यत्र आद्यन्तशब्दस्य यः एकदेशः वर्तते अन्त इति शब्दः, आद्यन्तशब्दैकदेशस्य अन्तशब्दस्य तन्मात्रे नाम अन्तशब्दः यः वर्तते तस्मिन्नेव स्वरितत्वप्रतिज्ञाबलेन नाम तत्र स्वरितत्वं वर्तते अनुवृत्तिसम्भवात्। यत्र प्राचीने तत्र वयं स्वरितेनाधिकारः इत्यत्र विषयः स्पष्टः भविष्यति। प्राचीनसमये अष्टाध्याय्याः सूत्रपाठेषु ये अधिकाराः भवन्ति स्म अथवा येषां पदानाम् अनुवर्तनं तत्र अग्रिमेषु सूत्रेषु भवति स्म, तेषु पदेषु स्वरितचिह्नं स्थाप्यते स्म। तस्य उच्चारणमपि तथैव भवति स्म। अस्माभिः समाहारः स्वरितः इति पठितमेव, तस्यादितोदात्तमर्धहर्स्वम् इत्यपि पठितम्। अतः पुरा एवं भवति स्म, नाम तत्र स्वरितत्वचिह्नं स्थाप्यते स्म। तत्र अष्टाध्याय्यां स्वरितचिह्नानि दृष्ट्वैव ज्ञायते स्म, नाम यस्य उपरि स्वरितचिह्नं स्थापितं वर्तते तस्य अग्रे अनुवर्तनं भवति, नाम तत्पदम् अग्रे अपि गमिष्यति इति। तर्हि कदाचित् अष्टाध्याय्याः पाठे तथा चिह्नानि आसन्, अधुना तु तानि चिह्नानि अथवा तस्य स्वरितत्वम् अस्माभिः व्याख्यानेन ज्ञायते। कथयति तन्मात्रे स्वरितत्वप्रतिज्ञाबलेन, नाम अन्त इत्यत्रैव स्वरितत्वं पठितं वर्तते, अस्माभिः प्रतिज्ञायते अभ्युपगम्यते, नाम अत्र स्वरितत्वं वर्तते। अतः अस्य एव स्वरितयुक्तस्य अन्त इति शब्दस्य अत्र अनुवृत्तेः सम्भवः भवति, नाम तस्य एकदेशस्यापि अनुवृत्तेः सम्भवः भवति इति।
प्रतिज्ञाबलेन नाम तादृशज्ञानविशेषबलेन अस्माभिः इदं ज्ञायते। तादृशी प्रतिज्ञा च कथं भवति नाम तदेव तत् परम्परया पाणिनीयशिष्यपरम्परया अस्माकं कृते एतादृशाः विषयाः अपि लभ्यन्ते अथवा प्रकृते व्याख्यानबलात्। अतः आद्यन्तौ इत्यस्मात् सूत्रात् अन्त इत्यस्य एव अनुवर्तनम् अत्र भवति इति, न तु आदि इत्यस्य। अतः एव तस्मात् परः तस्य एव अन्तावयवः मित् भवति इत्युच्यते। समीचीनम्। अग्रे कथयति तत् पश्यन्तु। आदिग्रहणम् अनुवर्त्य परादित्वाभ्युपगमे तु वारिणीति बहुवचने सर्वनामस्थाने चासम्बुद्धौ इति नान्तस्य अङ्गस्य विहितः दीर्घो न सिद्ध्येत् इति। समीचीनम्। इदानीं वारीणि इति प्रयोगः अस्माभिः एकवारं साधितः वर्तते, भवन्तः स्मरेयुः। तत् प्रयोगम् अत्रैव अस्मिन्नेव नाम मिदचोन्त्यात् परः इत्यस्य उदाहरणत्वेन एव तद् उदाहरणम् अस्माभिः उक्तम् आसीत्। एवं किल। तर्हि तस्य रूपसिद्धिः आदौ सम्यक्तया पुनः स्मर्तव्या, ततः परम् अत्रत्यः विचारः स्पष्टः भविष्यति। अत्र विचारः अस्माभिः क्रियमाणः वर्तते, नाम यदि आदिः इत्यपि अनुवर्तेत, कुतः आद्यन्तौ टकितौ उक्तं खलु, आदिग्रहणम् अनुवर्त्य। यदि आदिग्रहणमेव अत्र अनुवर्तेत, अन्तग्रहणम् अत्र नानुवर्तेत, आदि इत्येव स्यात्, तर्हि वारीणि इत्यस्य रूपसिद्धिं पुनः विचारयन्तु। वारि शब्दः, ततः जस् प्रत्ययः, जस् स्थाने जස්සशोः शि इत्यनेन इ, वारि इ, इकोचि विभक्तौ इत्यनेन सूत्रेण नुमागमः भवति। समीचीनम्। इदानीम् आदि इत्यस्य अनुवर्तनं यदि कृतं तर्हि किमुक्तम् अत्र पश्यन्तु। आदिग्रहणम् अनुवर्त्य परादित्व अभ्युपगमे तु नाम तर्हि सूत्रार्थः कथं भविष्यति तत् पश्यन्तु उपरि। अन्तशब्दस्य स्थाने आदीति योजनीयं। यदि आदि इत्यस्य ग्रहणं कुर्मः तर्हि सूत्रार्थः कथं भविष्यति एकवारं सूत्रार्थं कृत्वा पश्यामः। यदा आदि इत्यस्य अनुवर्तनं स्वीक्रियमाणम् अस्माभिः अस्ति तर्हि यदि अचां मध्ये यः अन्त्यः तस्मात् परः तस्य एव आद्यवयवः मित् स्यात् इति भविष्यति सूत्रार्थः, न तु अन्तावयवः इति अर्थः भविष्यति। तर्हि प्रकृते नुम् कस्य उक्तः इति चेत् वारि इति शब्दस्य उक्तः। तस्य अन्त्यः अचकः वारि इत्यत्र रकारोत्तरवर्ति इ इति। तस्य अन्तावयवः न, परन्तु तस्य आद्यवयवः भविष्यति यदि आदिशब्दस्यापि अनुवर्तनं कृतं। तर्हि का स्थितिः भविष्यति? वा र न इ अपरः इ यः जस् स्थाने लब्धः वर्तते, नाम सर्वविधापि अनिष्टता भविष्यति। तेन किं? तेन सर्वनामस्थाने चासम्बुद्धौ इत्यस्य प्रवृत्तिः न भविष्यति। सर्वनामस्थाने चासम्बुद्धौ इत्यस्य प्रवर्तनं तदा एव भवति यदा वारि इत्यत्र रेफोत्तरवर्ती यः अन्त्यः अच् अस्ति इकारः तस्य अन्तावयवत्वेन आगत्य न इति तिष्ठति। ततः परमेव सर्वनामस्थाने चासम्बुद्धौ इत्यस्य प्रवृत्तिः भवितुम् अर्हति। तस्य च प्रवृत्तिं वयम् अग्रिमे पाठे सर्वनामस्थाने चासम्बुद्धौ इत्यस्य सूत्रार्थविचारं सामान्येन सूत्रार्थविचारम् आदाय अग्रिमे पाठे करिष्यामः। अस्याः पङ्क्तेः अपि पूर्णतया समन्वयनम् अग्रिमे पाठे भविष्यति। सद्यः भवन्तः अत्र पूर्वपक्षः यः आरब्धः वर्तते तं पूर्वपक्षम् आदाय केवलं सज्जाः भवन्तु अग्रिमपाठाय। नाम यदि आदिग्रहणम्
आद्यन्तौ टकितौ इत्यस्मात् आदिग्रहणम् इत्यपि अनुवर्तेत अथवा तस्य एव अत्र अनुवृत्तिः स्वीक्रियेत तर्हि का अनिष्टता स्यात् अनिष्टता च या भविष्यति कथं च भविष्यति तद्वयम् अग्रिमपाठे तद्विषये अग्रिमपाठे चर्चां करिष्यामः। अस्य पाठस्य अत्रैव उपसंहारः क्रियते। मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च मिदचोन्त्यात् परः इति परिभाषा अस्माकं प्रचलति। अग्रिमपाठे वयम् अस्यां परिभाषायां ये विचाराः अवशिष्टाः वर्तन्ते तान् विचारान् अपि करिष्यामः। पञ्चमः पाठः समाप्तिं गतः परिभाषाप्रकरणस्य। सर्वेभ्यः श्रोतृभ्यः नमः।